नारायणाखिल गुरो भगवन् नमस्ते सर्वत्र गोविंद नाम संकीर्तनम गोविंद गोविंद सद्गुरुनाथ महाराज की जय श्रीमन्नारायणीयम 96 दशकम विभूति योगम त्वं हि ब्रह्मैव साक्षात् परमुर्महिमन्नक्षराणामकारः तारो मन्त्रेषु राज्ञा मनुरसि मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयो नागानामस्य नन्तः सुरसरिदपि च स्रोतसां विश्वमूर्ते ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थो भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्त्यन्तस्त्वद्विभूतेः विकसदतिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रधानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति शनकैः सन्त्यजन्तो लभन्ते सत्ता स्फूर्तिप्रियत्वात्मकम् अखिलपदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धं ज्ञानं कर्मापि भक्तिः त्रितयमिह भवत्प्रापकं तत्र तावन् निर्विण्णानामशेषे विषयैः भवेत् ज्ञानयोगेऽधिकारः सक्तानां कर्मयोगत्वयि विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्ताः त्वयि च धृतरसा भक्तियोगो ह्यमीषां ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशान् मत्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन्न खगो नारको वा आविष्टं मां तु दैवात् भवजलनिधि भूतायिते मत्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवातायितस्तारयेताः अव्यक्तं मार्गयन्तः श्रुतिभिरभिनयैः केवलज्ञानलुब्धाः क्लिश्यन्तेतीव सिद्धिं बहुतरजनुषाम् अन्त एवाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफलेनन्वयं भक्तियोगः त्वामूलादेव हृद्यः त्वरितमयि भवत्प्रापको वर्धतां मे ज्ञानायैवाति यत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यस्तस्य मुक्तिकराग्रे त्वध्यानेऽपीह तुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोः अभ्यासादाशु शक्यं तदपि वशयितुं त्वत्कृपाचारुताभ्यां निर्विण्णः कर्ममार्गे खलु विषमतमे त्वत्कथाधौ च गाढं जातश्रद्धोऽपि कामानयि भुवनपते नैव शक्नोमि हातुं तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्ध्या भुजंस्तान् पुष्णीयां भक्तिमेव त्वयि हृदयगते मंक्षुनक्ष्यन्ति संगाः कश्चित् क्लेशार्जितार्थक्षयविमलमतिरुध्यमानो जनौघैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहा वा चेतो मे दुःखहेतुस्तदिह गुणगणं भावयत् सर्वकारीत् उक्त्वा शान्तो गतस्त्वा मम च कुरु विभो तादृशीं चित्तशान्तिम् ऐलप्रागुर्वशीं प्रत्यतिविवशमना सेवमानश्चिरं तां गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन् त्वद्भक्तिं प्राप्य पूर्णः सुखतरमचरत् तद्वदुद्धूय संघं भक्तोत्तं संक्रिया मां पवनपुरपते हन्त मे रुन्दिरोगान् नारायणाखिल गुरो भगवन् नमस्ते सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।